ॐ श्री परमात्मने नमः। अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः। वदतु। ॐ श्री परमात्मने नमः। अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः। श्रीभगवानुवाच। श्रीभगवान् उवाच। अभयं सत्त्वसंशुद्धिः अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञश्च दानन्दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् स्वाध्यायस्तप आर्जवम् अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् दानन्दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम् अहिंसा सत्यमक्रोधः अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् दया भूतेष्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम् मार्दवम् ह्रीरचापलम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम् दया भूतेष्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम् अहिंसा सत्यमक्रोधः
त्यागशान्तिरपैशुनं दयाभूतेष्वलोलुप्त्वं मार्दवं धीरचापलम् तेजः क्षमा धृतिः शौचम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता अद्रोहो नातिमानिता भवन्ति सम्पदन् दैवीम् भवन्ति सम्पदन् दैवीम् अभिजातस्य भारत अभिजातस्य भारत तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदन् दैवीम् अभिजातस्य भारत भवन्ति सम्पदन् दैवीम् अभिजातस्य भारत तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदन् दैवीम् अभिजातस्य भारत तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदन् दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम् पार्थसम्पदमासुरीम् दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम् अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम् दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम् दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम् तत्र एकः प्रश्नोऽस्ति फ नास्ति खलु संस्कृते आम् तर्हि कथं वा क्रोधः पारुष्यमेव च आगच्छति तत्र आम् अत्र क्रोधः पारुष्य इत्यत्र विसर्गः आसीत् पूर्वं क्रोधः पारुष्यमेव च इति अत्र विसर्गस्य परम् आफ्टर् द विसर्ग पकारः अस्ति we have प अतः विसर्गस्य फ इति उपध्मानीयः it converts into a sound called upadhmaniya which sounds like फ अतः क्रोधः
पारुष्यमेव च इति. When you blow your air over your lips, that is the sound that you get. Krodhah parushyameva cha. उपध्मानीय अस्तु धन्यवादः दैवी सम्पद्विमोक्षाय दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता निबन्धायासुरीमता मा शुचः सम्पदन् दैवीम् मा शुचः सम्पदन् दैवीम् अभिजातोऽसि पाण्डव अभिजातोऽसि पाण्डव दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदन् दैवीम् अभिजातोऽसि पाण्डव मा शुचः सम्पदन् दैवीम् अभिजातोऽसि पाण्डव दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदन् दैवीम् अभिजातोऽसि पाण्डव दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदन् दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैव आसुर एव च दैवो विस्तरशः प्रोक्तः दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु आसुरं पार्थ मे शृणु द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु आर्य तत्र शृणु नु ह्रस्व अस्ति किल आमाम् अत्र शृणु इति ह्रस्वः किन्तु पादस्य अन्ते अस्ति द स्वर उ इज एट द एंड ऑफ द क्वार्टर अतः उकारस्य दीर्घत्वम् अथवा गुरुत्वम् इति स्वीकर्तुं शक्यते यू कैन बाय चॉइस elongate the u or you may not for example आसुरं पार्थ मे शृणु आसुरं पार्थ मे शृणु तदपि शक्यते आसुरं पार्थ मे शृणु इति गीतवत् शक्यते
आसुरं पार्थ मे शृणु। आम् आम्। अपि तु तत्र प्रथमे वाक्ये हा किञ्चित् एक्स्क्लमेशन् मार्क् अस्ति खलु? आम्। अत्र तस्य एक्स्क्लमेशन् चिह्नस्य अर्थः छन्दोभङ्गः इति। अर्थात् at 1 or 2 places, that is at 1 or 2 positions in the meter, the chandas, the anushtup chandas is broken. For example, dvau bhuta sar gau lokesmin. Atra chand anushtup chandasi panchama aksharam laghu bhavet. It should be a short syllable. But here, due to unavoidable reasons of grammar, it has become gau, which is a guru. अतः अत्र छन्दोभङ्गः. There is a small discrepancy in the chandas. To denote that, we have put an exclamation mark, and it is in the original itself. अस्तु, धन्यवादः, अवगतम्। अस्तु। प्रवृत्तिं च निवृत्तिं च प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः जनान विदुरासुराः न शौचन्नापि चाचारः न शौचन्नापि चाचारः न सत्यन्तेषु विद्यते न सत्यन्तेषु विद्यते प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचन्नापि चाचारः न सत्यन्तेषु विद्यते न शौचन्नापि चाचारः न सत्यन्तेषु विद्यते प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचन्नापि चाचारः न सत्यन्तेषु विद्यते प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचन्नापि चाचारः न सत्यन्तेषु विद्यते। तत्र सत्यम् अस्ति खलु? अत्र सत्यम् इति मूलतः अस्ति सत्यं सत्यम् इति, किन्तु when the anuswara, which is the satyam, the makara in the anuswara is followed by ta, yada pare takarah asti tada ta iti vargah asti ta tha da dha na, atah tasya panchama aksharam, the anuswara changes into the 5th letter of the row of ta, which is ta, tha, da, dha and na. No. So it becomes satyan. It's called a sandhi. Sandhi called the parasavarna sandhi. परसवर्ण संधि। धन्यवादः। असत्यमप्रतिष्ठन्ते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् जगदाहुरनीश्वरम् अपरस्परसम्भूतम् अपरस्परसम्भूतम् किमन्यत् कामहैतुकम् किमन्यत् कामहैतुकम् असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतम् किमन्यत्
कामहैतुकम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् अस्तु अग्रिमायां कक्षायाम् इतरान् श्लोकान् गास्यामः। धन्यवादः। अनेके धन्यवादाः आर्य। श्री गुरुभ्यो नमः। धन्यवादः।